ನಮಸ್ಕಾರ ಭಕ್ತರೇ. ಇಂದು ಈ ವರ್ಷದ ಅದ್ಭುತವಾದ ದಿನ. ಏಕೆಂದರೆ ಇವತ್ತು ಪಿತೃಪಕ್ಷದ ಷಷ್ಠಿ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀ ನಾಗೇಶ್ವರ ಸ್ತುತಿ ಎನ್ನುವ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರವನ್ನು ಯಾವ ಭಕ್ತರು ಇಂದು 3 ಹೊತ್ತು ಭಕ್ತಿಯಿಂದ ಹಾಗೂ ನಂಬಿಕೆಯಿಂದ ಕೇಳುತ್ತಾರೋ ಅವರಿಗೆ ಲಕ್ಷ್ಮೀ ತಾಯಿಯ ಹಾಗೂ ನಾಗೇಶ್ವರ ದೇವರ ಕೃಪೆಯಿಂದ ಸಕಲೈಶ್ವರ್ಯ ದೊರೆಯುತ್ತದೆ. ನಾಗದೋಷ ಮತ್ತು ಕಾಳಸರ್ಪ ದೋಷಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ. ಕುಲದಿಂದ ನಡೆದುಕೊಂಡು ಬಂದ ಶಾಪ ಮತ್ತು ಪಾಪ ಪರಿಹಾರವಾಗುತ್ತದೆ ಮತ್ತು ಸಮೃದ್ಧ ಜೀವನ ದೊರೆಯುತ್ತದೆ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ. ಇತ್ಯರ್ಜುನಂ ವಾಸುದೇವಸ್ತತೋಕ್ತ್ವಾ ಸ್ವಕಂ ರೂಪಂ ದರ್ಶಯಾಮಾಸ ಭೂಯಃ ಆಶ್ವಾಸಯಾಮಾಸ ಚ ಭೀತಮೇನಂ ಭೂತ್ವಾ ಪುನಃ ಸೌಮ್ಯವಪುರ್ಮಹಾತ್ಮ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ. ಸಂಜಯನು ಅಂದದ್ದು ಹೀಗೆ ವಾಸುದೇವನು ಅರ್ಜುನನಿಗೆ ಹೇಳಿ ಮತ್ತೆ ತನ್ನ ನಿಜ ರೂಪವನ್ನು ತೋರಿಸಿದನು. ಮತ್ತೆ ಸೌಮ್ಯ ರೂಪನಾಗಿ ಆ ಮಹಾತ್ಮನು ಅಂಜಿದ ಆ ಅರ್ಜುನನನ್ನು ಸಮಾಧಾನಗೊಳಿಸಿದನು ಎಂದು. ಭಕ್ತರೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ತಂದೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೇಳಿ. ಲಕ್ಷ್ಮೀಪತೇಃ ಸಪರ್ಯಂಕಃ ಶಂಭೋಃ ಸರ್ವಾಂಗಭೂಷಣಃ ಫಣೀಶಃ ಪರಮೋದಾರಃ ಶಾಪಪಾಪನಿವಾರಕಃ. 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 ಲಕ್ಷ್ಮೀಪತೇಃ ಸಪರ್ಯಂಕಃ ಶಂಭೋಃ ಸರ್ವಾಂಗಭೂಷಣಃ
फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः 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 फणीशः परमोदारः शापपापनिवारकः
लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः
लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः
लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः
लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः फणीशः परमोदारः शापपापनिवारकः